ॐ श्री गणेशाय नमः। अथ श्री हनुमान कवचम्। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः हनुमान देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः। मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित्। चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरं। केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदम नाभश्च निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं
नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान्
ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयं। जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः
श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ वक्षः पात्वश्मवक्षःग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शनसंहितायां हनुमान् कवचं श्रीहनुमद्देवार्पणमस्तु कन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च
कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता। को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम्। सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः। श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम्। अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः। मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं। देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना जितः। यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु फालं भालेक्षणः प्रभुः। कर्णौ पात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित्। चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरं। केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदम नाभश्च निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः। ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयं। जले ग्रहहरः पातु वने लङ्कावनान्तकृत। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः।
संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षः ग्नो
महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना जितः यां यां पात्पञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो
वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षःघ्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं
यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ वक्षः पात्वश्मवक्षःग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते
विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु फालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान्
सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः
अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षः ग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं
प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु फालं भालेक्षणः प्रभुः कर्णौ पात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ वक्षः पात्वश्मवक्षःग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शनसंहितायां हनुमान्कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष
यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनीभञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शनसंहितायां हनुमान् कवचं श्रीहनुमद्देवार्पणमस्तु।